हरिहिो अरुणाचलेश्वरि दिव्यनामावणि ॐ शोणाद्रीशाय नमः ॐ अरुणाद्रीशाय नमः ॐ देवाधीशाय नमः ॐ जनप्रियाय नमः ॐ प्रसन्नरक्षकाय नमः ॐ धीराय नमः ॐ शिवाय नमः ॐ सेवकवर्धकाय नमः ॐ मक्षिपेयामृतेशाय नमः ॐ स्त्रीपुंभावप्रदायकाय नमः ॐ भक्तविज्ञप्तिसन्धाताय नमः ॐ दीनबन्धविमोचकाय नमः ॐ मुखराङ्घ्रिंपतये नमः ॐ श्रीमन्तये नमः ॐ मृडाय नमः ॐ मृगमदेश्वराय नमः ॐ भक्तप्रेक्षणकृते नमः ओ साक्षिणे नमः ॐ भक्तदोषनिवर्तकायै नमः ॐ ज्ञानसम्वन्धनाथाय नमः ॐ श्रीहालाहलसुन्दराय नमः महैश्वर्यदाताय नमः ॐ स्मत्यसर्वाघनाशकाय नमः ॐ यत्यस्तन्नृत्यध्वजधृत् नमः ॐ सकान्त्यै नमः ॐ नटनेश्वराय नमः ॐ सामप्रियाय नमः ॐ कलिध्वंसिने नमः ॐ वेदमूर्तये नमः ॐ निरञ्जनाय नमः ॐ जगन्नाथाय नमः ॐ महादेवाय नमः ॐ त्रिनेत्राय नमः त्रिपुरान्तकाय नमः ॐ भक्तापराधसोढवे नमः ॐ योगीशाय नमः ॐ भोगनायकाय नमः ॐ बालमूर्तये नमः य नमः ॐ धर्मरक्षकाय नमः ॐ वृषध्वजाय नमः ॐ हराय नमः ॐ गिरीश्वराय नमः ॐ भर्गाय नमः ॐ सकाय नमः ॐ स्मरान्तकाय नमः ॐ मन्धकरिपुवे नमः ॐ सिद्धराजाय नमः ॐ दिगम्बराय नमः ॐ आरामप्रियाय नमः ईशानाय नमः ॐ भस्मरुद्राक्षलाञ्छनाय नमः ॐ श्रीपतये नमः ॐ शङ्कराय नमः ॐ सृष्टये नमः ॐ सर्वविघ्नेश्वराय नमः ॐ मनघाय नमः ॐ गङ्गाधराय नमः ॐ क्रतुध्वंसिने नमः ॐ विमलाय नमः ॐ नागभूषणाय नमः ॐ मरुणाय नमः ॐ बहुरूपाय नमः ॐ विरूपाक्षाय नमः ॐ अक्षराकृतये नमः ॐ अनादियै नमः ॐ मन्तरहितायै नमः ॐ शिवकाम्यायै नमः ॐ प्रभवे नमः ॐ सच्चिदानन्दरूपायै नमः ॐ सर्वात्मने नमः ॐ जीवधारकायै नमः ॐ स्त्रीसङ्गवामसुभगाय नमः ॐ विधिने नमः ॐ विहितसुन्दराय नमः ॐ ज्ञानप्रदाय नमः ॐ मुक्तिदाताय नमः ॐ भक्तवाञ्छितदायकाय नमः आश्चर्यवैभवाय नमः ॐ काम्याय नमः ॐ निरवद्याय नमः ॐ निधिप्रदाय नमः ॐ शूलिने नमः ॐ पशुपतये नमः ॐ शम्भवे नमः ॐ स्वयंभुवेवे नमः ॐ गिरीशाय नमः ॐ मृदये नमः समाप्तं हरि ॐ